अकारान्तः पुल्लिङ्गो यूष शब्दः प्रथमा यूषः यूषौ यूषा द्वितीया यूषं यूषौ यूषान् यूष्णः तृतीया यूषेण यूष्णा यूषाभ्यां यूषभ्यां यूषैः यूषभिः चतुर्थी यूषाय यूष्णे यूषाभ्यां यूषभ्यां यूषेभ्यः यूषभ्यः पंचमी यूषात् यूषात् यूष्णः यूषाभ्यां यूषभ्यां यूषेभ्यः यूषभ्यः षष्ठी यूषस्य यूष्णः यूषयोः यूष्णोः यूषाणां यूष्णां सप्तमी यूषे यूष्णे यूषणी यूषयोः यूष्णोः यूषेषु यूषासु संबोधनं हे यूष हे यूषौ हे यूषाः इति।